वैयाकरणाः मत्सविधे पत्रम् आगतम् यत् पाणिनीयं व्याकरणं सर्वशास्त्रोपकारकम् इति। भवन्तः सर्वे जानन्ति सर्वमपि व्याकरणं भाषान्तरीयञ्च सर्वमपि व्याकरणं तत्तत् भाषीय सर्व तत्तत्शास्त्रीय वाङ्मयोपकारकं भवति। पुनः पाणिनीयं व्याकरणं सर्वशास्त्रोपकारकम् इति आयोजकैः केन्द्रीभूतः विषयः यः समारोपितः तत्र अहम् उत्प्रेक्षे यत् इदं पाणिनीयं व्याकरणं त्रिरूपं प्रक्रियारूपं परिष्काररूपं दर्शनरूपं च अतएव सर्वशास्त्रोपकारकम् व्याकरणान्तराणि एवं न सन्ति। भवन्तः एतदपि जानन्ति कि यत् शंकर आदि शंकरात् बहु प्राचीन काले महावैयाकरणः भर्तृहरिः प्रथमायाम् एव कारिकायां लिखितवान् अनादिनिधनं ब्रह्म शब्द तत्वं तस्य ब्रह्मणा किं तत्वं किं स्वरूपं शब्द एव स्वरूपं शब्दस्य कीदृशः सच्चिदानंद घनः शब्दस्य सच्चिदानंद घनः यतो हि स स्वयमेव कथयति अथायम् आन्तरो ज्ञाता अथायम् आन्तरो ज्ञाता सूक्ष्मे सूक्ष्मे भागात्मनि स्थितः व्यक्तये स्वस्य रूपस्य आत्मनः रूपस्य व्यक्तये शब्दत्वेन विवर्तते। अतएव ब्रह्मणः रूपं शब्दः एव विवर्तवादः तच शब्द ब्रह्म शब्द रूपः ब्रह्म एक एव एकमेव यदाम्नातम् अत्र एकम् आम्नातम् इति कथनेनैव सर्वं वाक्यं सावधारणं भवति। एकं ब्रह्म इत्येव उच्येत। एवकारस्य अभिप्रायः भेद निवृत्तिः एकमेव वर्तते अन्यत् नास्ति। एकमेव यदाम्नातम् भिन्नं शक्ति व्यपाश्रयात् अपृथक्त्वेपि शक्तिभ्यः शक्त्वेनैव वर्तते। एवञ्च मम कथनस्य तात्पर्यं कि यत् ब्रह्माद्वैतवादः विवर्तवादश्च शंकरात् प्राचीन एव भर्तृहरिणा वैयाकरणेनैव प्रवर्तितः। अतएव शांकर वेदांतं व्याकरणम् उपकरोति। एवमेव अध्याहित कलाम यस्य काल शक्तिम उपाश्रिताः जन्मादयो विकारा खट भाव भेदस्य योनयः यथा शांकराः वदन्ति माया परिणामः जगदिदं परिणाम बाधोपि निरूपितः सांख्याभिप्रेतः अथ च मायाभिप्रेतः एवञ्च सांख्यमपि उपकरोति व्याकरण। अग्रे सर्वत्रैव हि वाक्यार्थः लक्ष्य एवेति ये विदुः भाट्टा तेपीह कुर्वन्ति लक्षणाया ग्रहे गतिम्। भाट्टा ते पीठमेवाहु लक्षणाया ग्रहे गतिम्। वयं वैयाकरणाः पदस्फोटवादिनः। पदाः तेषाम् अर्थाः परस्पर संबंधः तात्पर्याख्यया लक्षणया आकांक्षया वा संबंधः अवभासते इति कुमारिल भट्टस्य मतम्। सर्वे जानन्ति। वयञ्च वाक्यस्फोटोति निष्कर्षः वाक्यस्फोटाङ्गीकारे प्रभाकर मतमपि अन्विता भिधानमपि
व्याकरण सम्मतम अथ च वैयाकरणैः तावत् उपकृतं भवति। एवंच दर्शन रूपं यत् व्याकरणं तेन सर्वाणि शास्त्राणि उपकृतानि सन्ति। यत् परिष्कार रूपं यत् स्वरूपं परिष्कारे लक्षणानि लक्षणेषु पदानि एतत् पदं किमर्थम् इको यणसि यण पदं किमर्थम् अच्छस्य एतावताम् अचाम् उपस्थितिः एवं रूपेण यः परिष्कारः वर्तते तेन तर्कशास्त्रस्य उपकारः। किंच शाब्दबोध प्रसंगे नैयायिकानां मीमांसकानां चंचु प्रवेशम भवन्तः जानन्ति च प्रक्रिया रूपम यत् स्वरूपम वर्तते पाणिनीय व्याकरणस्य तदेव वाङ्मयोपकार मंगलाचरण रूपेण मया यत् पद्यं पठितम् एषो स्वमेधान् शतमाजः अत्र तावत् एषः पदेन कुलपतिः भवद्भिः ज्ञायते किंतु श्रीमद्भागवते यत्र अयं श्लोकः वर्तते तत्र एष पदेन राजा पृथुः गृहीतः। पृथोः राज्याभिषेकात् परं राज्याभिषेक काले एव बन्दिनः तं स्तुवन्ति एषो स्वमेधान् शतमाजाहार। तदानीं तु राज्याभिषेकः एकमपि अश्वमेधं नैव कृतवान् कथम आजहार कृतवान् कथम। यदि प्रक्रिया न भिज्ञः स्यात् कोऽपि तदा तु एतादृशम् एव अनुवादं कुर्यात् अथवा अवबोधं कुर्यात् कि स तावत् शतम् अश्वमेधान् कृतवान्। हाँ, कुलपतिः शतम् अश्वमेधान् कृतवान्। अरे इदानीं तु प्रथमः अश्वमेधः प्रारभते। अतएव जश्च तावत् प्रक्रियाभिज्ञः स तु आशंसायां भूतवच्च। अतएव हारा करिष्य अग्रिमः वाक्य सरस्वती प्रादुर्भावि यत्र प्रादुर्भावि कर्मणि प्रत्ययः कर्म क्रिया सरस्वती कर्ता आहोस्वित कर्म। यदि कर्ता भवेत् तदा तो सरस्वत्या एवं भवितव्यम्। कश्चित् अन्यः अवैयाकरणः कथयेत् भो अर्थप्रयोगः वर्तते एवं कथयेत् अर्थप्रयोगः। किंतु एवं नास्ति। स्वामी जी श्रीधर स्वामी लिखति कर्म कर्तरि चिण कर्म कर्तरि चिण। तर्हि यावत् वैयाकरणः सम्यक् वाक्येन नैव स्फोरयेत् कि अजः सरस्वतीं प्रादुरभिभवत् पृथुः अवतारः विष्णुः अवतारः तत् सर्वे देवा समागताः अतएव सरस्वती अपि अजः सरस्वतीं प्रादुरभिभवत् तत्र सौकर्यातिशयं द्योतयितुं अजः किं प्रादुरभिभवत् सरस्वती स्वयमेव प्रादुर्भूत यतो हि तत्र अवतारः संजातः। अस्यां स्थितौ सरस्वती यत् कर्म वर्तते तदेव कर्ता संजातः। अतएव कर्म यदा कर्ता भवति तदा कर्मवत् कर्मणा तुल्यक्रिया इत्यनेन कर्मवत् भावः। अथ च चिण भाव कर्मणो इत्यनेन चिलेश चिण अचिणो लुक तकारस्य लोकः आकार इति पदम्। किंतु कर्मवत् भावः सर्वत्र न भवति। देवदत्तः ग्रामं गच्छति ग्रामः निकटे वर्तते अत्यन्तं समीपे तत्र सौकर्यातिशयं द्योतयितुं ग्रामः गम्यते एवं नैव भवति। ग्रामः गच्छति देवदत्तः ग्रामं गच्छति देवदत्तः किं गच्छति ग्रामः स्वयमेव गच्छति ग्रामः गच्छति तत्र कर्मवत् भावः नास्ति यतो हि कर्मवत् क्रिया नास्ति। यत्र क्रियाकृत वैशिष्ट्यं कर्मणि लक्ष्यते अत्र तु प्रादुर्भावजन्या सरस्वत्याः दर्शनम् प्रादुर्भावाभावात् सरस्वत्याः अदर्शनम्।
क्रियाकृत वैलक्षण्यम वर्तते, यत्र वैलक्षण्यम भवति तत्र तावत् कर्मवद् भावः अथ च तादृशं रूपं भवेत्। एवमेव भो प्रक्रिया रूपं तु तावत् सर्वत्रैव उपयोगी आदि कर्मणिक्तः क्वचि चांतर बहिः पातो वृतः, पातो वृतः क्रि धातु सकर्मक कर्तरि कथम तावत् अक्ता प्रत्यय स्यात्, पातः वृतः। हाँ, स्वामी जी लिखति कर्तरि कर्तरिक्तः, कर्तरि केवल एवमेव एतादृशमेव वाक्यं कर्तरि आदि कर्मणिक्तः कर्तरि, अत्र आदि कर्म वर्तते, अर्थात त्वचा त्वच यदा समुत्पन्ना त्वच समुत्पन्न समकालात् एव वायोः आवरणम् आवृत्य स्थितः, पूर्वं त्वक् संजाता तदनन्तरं वायु तम् आवृतवान् एवं नास्ति, तत्समकालमेव आदि कर्मणि आदि कर्मणिक्तः एवं रूपेण किं किं कथयामि, सर्वाणि प्रक्रिया रूपम यदि न जानाति तर्हि वाङ्मयस्य संस्कृत वाङ्मयस्य सम्यक् अवबोधं कर्तुम् अनुवादं वा कर्तुं बोधयितुं नैव शक्नोति। भो इदानीं मम चित्र एकं पूर्ववृत्त चित्रं मम पटले आयात्, यतोहि एते तावत् IIT हैदराबादतः समागताः। पूर्वं राष्ट्रीय संस्कृत संस्थानस्य इदानीन्तनस्य केन्द्रीयविद्यालयस्य द्वौ विद्वांसौ IIT मध्ये भाषा शोधकर्तृत्वेन नियुक्तौ आस्ताम्। पूर्वं तत्र के मिश्रा अथ च मुरलीधर पाण्डेयः, तदनन्तरं के सेठी महोदयस्य काले उभौ तावत् एकः प्राचार्य सञ्जातः परश्च मंत्रालये समागतः, पदं रिक्तं जातं। तर्हि स्वभाषानुभागः IIT हैदराबाद मध्ये आसीत्, ये गंगानाथ झा मध्ये स्थानान्तरितः। तत्र अहं प्रथम वक्तृ व्याख्यातृपदे अहं नियुक्तः। तदानीन्तनानां विदुषां ऋषि महोदयानां के सेठी महोदयानां एतादृशः संकल्पः आसीत् कि जत संस्कृत भाषा सर्वासु क्षेत्रीय भाषासु अस्ति, अतएव तत्त क्षेत्रीय भाषया सह भाषासु जे संस्कृतस्य तद्भवाः तत्सम शब्दाः तेषां कश्चन कोशः निर्मेयः। तत्रैव अहं पंजाबी संस्कृत शब्दकोशम् अत्र निर्मितवान्। तत्र 16,000 शब्दाः सन्ति। पंजाबी भाषायाः वैशिष्ट्यम् अस्ति कि पंजाबी भाषायां तद्भव शब्दाः एव प्रायः सन्ति, तत्सम शब्दाः तु बंगाली भाषायां सन्ति, अन्यत्र वा, किन्तु पंजाबी भाषायां सर्वे तद्भव शब्दाः सन्ति। तदनन्तरं मम अन्यत्र स्थानान्तरणं जातं, तत् प्रकल्पः तत्रैव पंजाबी संस्कृत शब्दकोश प्रकाशनेन सह एव स्थगितः। यदि पश्चात भोपाल मध्ये अहम मालवी संस्कृत शब्दकोश, बुंदेली संस्कृत शब्दकोश एतद्वयं प्रकाशितम्। एवमेव तेलुगु, तमिल, कन्नड़ अथ च गुजराती, मराठी संस्कृत भवेत्, मराठी संस्कृत शब्दकोशः भवेत्। तर्हि एतादृशः प्रकल्पः आसीत् कि यत् तेषु शब्दकोशेषु जानि समानानि क्रियापदानि, जानि सर्वेषु कोशेषु समानानि संज्ञापदानि, जानि च समानानि विशेषणानि, जानि च अव्ययानि, तानि संकलय्य कश्चन एतादृशः एकः पाठ्यक्रमः, तादृशी पाठ्यमाला पाठ्यपुस्तकं भवेत्, यच्च पाठ्यपुस्तकं सार्वदेशिकं भवेत्। एतादृशः कश्चन प्रकल्पः अत्र गंगानाथ झा परिसरे एव आसीत्। तत्रैव अहम् आसम्, अतएव भवतां दर्शनेन तस्य स्मरणं जातम्। अयि विद्वांसः भवन्तः जानन्ति, सर्वापि रचना
कमपि कमपि लक्ष्य विशेषम उद्देश्य संभवति। पाणिने भगवान पाणिनि तावत लौकिकम वैदिकम समग्रम वाङ्मय पपुः एकम मत्वा तादृशम अष्टाध्यायी सामान्य विशेष भावेन तावत वैज्ञानिक विधिना वैकल्पितः यच्च विधि भाषांतरेषु न भूतः न भविष्यति यथा भरतनाट्य शास्त्रम न भूतः न भविष्यति तथैव अष्टाध्यायी। किंतु पतंजलि कालात् परमेव मंदायुषः अल्पबुद्धीन् पाठकान् समुद्दिश्य क्रिया ग्रंथाः प्रारब्धाः। तत्र चंद्रगोमिनः सर्वप्रथमं चांद्र व्याकरणं, सर्ववर्मणः कातंत्र व्याकरणं, नवम शताब्द्यां धर्मकीर्तेः रूपावतारः, अथ च बोपदेवस्य सारस्वत व्याकरणम्, अथ च भट्टोजी दीक्षित प्रपितामहस्य रामचंद्रस्य प्रक्रिया कौमुदी, तदनन्तरं निष्कर्ष रूपेण सिद्धांत कौमुदी समागता। एतेषां समेषां प्रक्रिया ग्रंथानाम् आलोडनं कृत्वा अहं तत्र प्रत्ययानां किं अनुबंधं स्वरूपं कस्य अर्थः का च प्रकृतिः परिनिष्ठितं रूपं च किम् एतत् सर्वं संस्कृत के प्रत्ययों का भाषा शास्त्रीय पर्यालोचन इति ग्रंथे व्यवस्थापितं। स ग्रंथ प्रकाशिता इतः एव प्रकाशिता स आपणेपि नास्ति। तदाधृत्य एकैकं प्रकरणं नीत्वा बहवः शोधग्रन्थाः सञ्जाताः। एवमेव कश्चित् कृत् प्रत्ययम् आश्रित्य कश्चित् तद्धित् प्रत्ययम् आश्रित्य एवं रूपेण। एवमेव वैयाकरण सिद्धांत कौमुद्या अपि तत्र टीकाः आचार्य कक्षायां पाठ्यन्ते। नागेश भट्टस्य वस्तुतः शिरोमणि टीका तत्र कश्चन संदेहः नास्ति, किन्तु ततोपि प्राचीना किंचित प्राचीना सिद्धांत रत्नाकरः अप्रकाशितः तादृशा एव प्रौढः ग्रन्थः अत्रैव ग्रंथालये मया लब्धः स्वचतुर्षु भागेषु संस्थानात् एव प्रकाशितः। तमपि अधिकृत्य बहवः शोध प्रबंधाः प्रस्तुताः प्रस्तूयमाणाश्च सन्ति। अथ च पाठकान् उद्दिश्यैव सम्प्रति संगणकम् अधिकृत्य भिन्न सॉफ्टवेयर द्वारा पटल निर्माणं क्रियन्ते। अष्टाध्यायीम् अधिकृत्य पूजनीया महाविदुषी परम वैयाकरणा इत एव प्रणम्या पुष्पा दीक्षित महाभागा तत्र किम विलासपुर वास्तव्या स्वगृहे एव पंचशः छात्रान् भोजयित्वा आवासयित्वा स्वाध्यायी परंपरया व्याकरणं पाठयति। मत्ता ज्येष्ठा भवति तादृशी सा तावत् नव्य सिद्धांत कौमुदी रचितवती। तत्र ओझाजी अस्ति न वा ब्रजभूषण ओझा, तस्यापि साहाय्यं तत्र आसीत्, अस्यापि साहाय्यं तत्र आसीत्। स्वग्रन्थः संस्थाने नैव प्रकाशितः। इदानीं तेन सह सिद्धांत कौमुद्याः तत्र अथ च तत्र किं वैशिष्ट्यम् एतदपि आलोडनीयं वर्तते। एभिरेव शब्दैः अहं योजकानां संयोजकानां अथ च सहकारिणां अन्येषां समेषां वार्ताहराणां कर्मचारिणां सर्वेषां तावत् अहम् आभारं व्यनज्मि। इन्हीं शब्दों के साथ मैं प्रणाम करता हूँ। जय तु भारतम, जय तु संस्कृतम।